सर्वेश्वराभ्यां नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः मस्ती माता पिता ने याद कर लेवाना मातृ पितृ चरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत् कर्म प्रदान देवताः गणपति राजा सहित मातृका देवताभ्यो नमो नमः ओम पुण्यां दीर्घमायुरक्षेत्रवन्दो ब्रह्मन्दो अक्षमुनियां देवायो ओम सुमगतदन्ताश्च कपिलो जिगजिकर्णक लम्बोदरश्च विज्ञाविघ्ननाशो विनायकः धूम्रकेतोर्गणाध्यक्षो बालचन्द्रो प्रजानकः राजचेतानि नामानि वरे दुनियान्तपेर्वे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे शङ्करस्यैव विघ्नस्य न जायते शुक्लां वरदं देवं सचिवर्णं चतुर्भुजं रत्नं वदनं ध्याये